శ్రీ మృత్యుంజయ మానసిక పూజా స్తోత్రం. కైలాసే కమనీయ రత్న ఖచితే కల్పద్రుమూలే స్థితం కర్పూరస్ఫటికేంద్ర సుందరతనుం కాత్యాయనీ సేవితం గంగాతుంగతరంగరంజిత జటాభారం కృపాసాగరం కంఠాలంకృతశేషభూషణమముం మృత్యుంజయం భావయే. ఆగచ్చ మృత్యుంజయ చంద్రమౌళే వ్యాఘ్రాజినాలంకృతశూలపాణే స్వభక్త సంరక్షణ కామధేనో ప్రసీద విశ్వేశ్వర పార్వతీశ భాస్వన్మౌక్తికతోరణైర్మరకత స్తంభాయుతాలంకృతే సౌధే ధూపసువాసితే మణిమయే మాణిక్యదీపాంచితే బ్రహ్మేంద్రామరయోగి పుంగవగణైర్యుక్తే చ కల్పద్రుమైః శ్రీమృత్యుంజయ సుస్థిరో భవ విభో మాణిక్యసింహాసనే. మందారమల్లీకరవీరమాధవీ పున్నాగనీలోత్పల చంపకాన్వితైః కర్పూరపాటీరసువాసితైర్జలైః ఆధత్స్వ మృత్యుంజయ పాద్యముత్తమం సుగంధపుష్పప్రకరైः సువాసితైः వియన్నదీ శీతలవారిభిः శుభైः త్రిలోకనాథార్తిహరార్ఘ్యమాదరాత్ గృహాణ మృత్యుంజయ సర్వవందిత హిమాంబువాసితైస్తోయైः శీతలైరతిపావనైः మృత్యుంజయ మహాదేవ శుద్ధాచమనమాచర. గుడదధి సహితం మధుప్రకీర్ణం సుఘృత సమన్విత ధేను దుగ్ధయుక్తం శుభకర మధుపర్కమాహరత్వం త్రినయన మృత్యుహర త్రిలోకవంద్య పంచాస్త్రశాంతః పంచాస్య పంచపాతక సంహర పంచామృత స్నానమిదం కురు మృత్యుంజయ ప్రభో. జగత్రయఖ్యాత సమస్తతీర్థైః సమాహృతైః కల్మషహారిభిశ్చ స్నానం సుతోయైः సముదాచరత్వం మృత్యుంజయానంత గుణాభిరామా. ఆనీతేనాతిశుభ్రేణ కౌశేయే నామరద్రుమాత్ మార్జయామి జటాభారం శివమృత్యుంజయ ప్రభో. నానాహేమ విచిత్రాణి చీన చీనాంబరాణి చ వివిధాని చ దివ్యాని మృత్యుంజయ సుధారయ. విశుద్ధముక్తా ఫలజాలరమ్యం మనోహరం కాంచన హేమసూత్రం యజ్ఞోపవీతం పరమం పవిత్రమాధత్స్వ మృత్యుంజయ భక్తిగమ్య. శ్రీగంధం ఘనసార కుంకుమయుతం కస్తూరికాపూరితం కాలేయేన హిమాంబునా విరచితం మందార సంవాసితం దివ్యం దేవ మనోహరం మణిమయే పాత్రే సమారోపితం సర్వాంగేషు విలేపయామి సతతం మృత్యుంజయ శ్రీ విభో. అక్షతైర్ధవళైర్దివ్యై సంయక్తిల సమన్వితైః మృత్యుంజయ మహాదేవ పూజయామి వృషధ్వజ. చంపక పంకజ పున్నాగైః కుందైః కరవీర మల్లికా కుసుమైః విస్తారయ జటాజూటం మృత్యుంజయ పుండరీక నయనాప్త. మాణిక్య పాదుకాద్వంద్వే మౌని హృత్పద్మమందిరే పాదౌ సత్పద్మసదృశౌ మృత్యుంజయ నివేశయ. మాణిక్యకేయూరకిరీటహారైः కాంచీమణిస్థాపితకుండలైశ్చ మంజీరముఖ్యాభరణైర్మనోజ్ఞైः అంగాని మృత్యుంజయ భూషయామి. గజవదన స్కందధృతే నాతి స్వచ్ఛేన చామరయుగేన చలదలకానన పద్మం మృత్యుంజయ భావయామి హృత్పద్మే. ముక్తాతపత్రం శశికోటిశుభ్రం శుభప్రదం కాంచనదండయుక్తం మాణిక్య సంస్థాపిత హేమకుంభం సురేశ మృత్యుంజయ తేర్పయామి. मणिमुकुरे निष्पटले त्रिजगद्गाढान्धकारसप्ताश्वे कन्दर्पकोटिसदृशं मृत्युञ्जय पश्य वदनमात्मीयं कर्पूरचूर्णं कपिलाद्यपूतं दास्यामि कालेय समन्वितं च समुद्भवं पावनगन्धधूपितं मृत्युञ्जयाङ्गं परिकल्पयामि। वर्तित्रयोपेतमखण्डदीप्त्या तमोहरं बाह्यमथान्तरं च साध्यं समस्तामरवर्गहृद्यं सुरेशमृत्युञ्जय वंशदीपं राजान्नं मधुरं नितान्तमृदुलं माणिक्यपात्रे स्थितं हिङ्गूजीरकसन्मरीचिमिलितैश्चाकैरनेकैः शुभैः पाकं संयगपूपसूपसहितं सद्योघृतेनाप्लुतं श्रीमृत्युञ्जय पार्वती प्रियविभो सापोषणं भुज्यतां। कूष्माण्डवार्ताकपटोलिकानां फलानि रम्याणि च कारवल्याः सुपाकयुक्तानि च सौरभाणि श्रीकण्ठमृत्युञ्जय भक्षयेश। शीतलं मधुरं स्वच्छं पावनं वासितं लघु मध्ये स्वीकुरु पानीयं शिवमृत्युञ्जय प्रभो। शर्करामिलितं स्निग्धं दुग्धान्नं गोघृतान्वितं कदलीफलसम्मिश्रं भुज्यतां मृत्युसंहरा। केवलमतिमाधुर्यं दुग्धैः स्निग्धैश्च शर्करामिलितैः एलामरीचिमिलितं मृत्युञ्जय भुङ्क्ष्व परमान्नं। रम्भाचूतकपित्थ कण्टकफलैर्द्राक्षारसस्वादुमत् खर्जूरैर्मधुरेक्षुखण्डसकलैः सन्नारिकेळाम्बुधिः कर्पूरेण सुवासितैर्गुडजलैर्माधुर्ययुक्तैर्विभो श्रीमृत्युञ्जय पूरय त्रिभुवनाधारं विशालोदरम्। मनोज्ञरम्भा नवखण्डखण्डितान् रुचिप्रदानान् सर्षपजीरकांश्च ससौरभान् सैन्धवसेवितांश्च गृहाण मृत्युञ्जय लोकवन्द्य। हिङ्गूजीरकसहितं विमलामलकं कपित्थमतिमधुरं बिसखण्डान् लवणयुतान् मृत्युञ्जय तेऽर्पयामि जगदीश। एलाशुण्ठीसहितं दध्यन्नं चारुहेमपात्रस्थम् अमृतप्रतिनिधिमाढ्यं मृत्युञ्जय देव भुज्यतां त्रिलोकेश। जम्बीरनीराञ्चितशृङ्गबेरं मनोहरानाम्रशलाटुखण्डान् मृदूपदंशान्नहसोपभुङ्क्ष्व मृत्युञ्जय श्रीकरुणासमुद्र। नागररामठयुक्तं सुललित जम्बीरनीरसम्पूर्णं मथितं सैन्धवसहितं पिबहर मृत्युञ्जय क्रतुध्वंसिन्। मन्दारहेमाम्बुजगन्धयुक्तैः मन्दाकिनी निर्मलपुण्यतोयैः गृहाण मृत्युञ्जय पूर्णकाम श्रीमत्परापोषणमभ्रकेश। गगनधुनी विमलजलैर्मृत्युञ्जय पद्मरागपात्रगतैः मृगमदचन्दनपूर्णैः प्रक्षालय चारुहस्तपदयुग्मं। पुन्नागमल्लिकाकुन्दवासितैर्जाह्नवीजलैः मृत्युञ्जय महादेव पुनराचमनं कुरु। मौक्तिकचूर्णसमेतैर्मृगमदघनसारवासितैः पूगैः पर्णैः स्वर्णसमानैर्मृत्युञ्जय तेऽर्पयामि ताम्बूलम्। नीराजनं निर्मलदीप्तिमद्भिः दीपाङ्कुरैरुज्ज्वलमुच्छ्रितैश्च घण्टानिनादेन समर्पयामि मृत्युञ्जयाय त्रिपुरान्तकाय। विरिञ्चि मुख्यामरवृन्दवन्दिते सरोजमत्स्याङ्कितचक्रचिह्निते ददामि मृत्युञ्जय पादपङ्कजे फणीन्द्रभूषे पुनरर्घ्यमीश्वर। पुन्नागनीलोत्पलकुन्दजाजी मन्दारमल्लीकरवीरपङ्कजैः पुष्पाञ्जलिं बिल्वदलैस्तुलस्या मृत्युञ्जयाङ्घ्रौ विनिवेशयामि। पदे पदे सर्वतमो निकृन्तनं पदे पदे सर्वशुभप्रदायकं प्रदक्षिणं भक्तियुतेन चेतसा करोमि मृत्युञ्जय रक्ष रक्ष मां। नमो गौरीशाय स्फटिकधवलाङ्गाय च नमो नमो लोकेशाय स्तुतविबुधलोकाय च नमः। नमः श्रीकण्ठाय क्षपितपुरदैत्याय च नमो नमः फालाक्षाय स्मरमदविनाशाय च नमः। संसारे जनितापरोगसहिते तापत्रयाक्रन्दिते नित्यं पुत्रकळत्रवित्तविलसत्पाशैर्निबद्धं दृढं गर्वान्धं बहुपापवर्गसहितं कारुण्यदृष्ट्या विभो श्रीमृत्युञ्जय पार्वती प्रिय सदा मां पाहि सर्वेश्वर। सौधे रत्नमये नवोत्पलदलाकीर्णे च तल्पान्तरे कौसेयेन मनोहरेण धवलेनाच्छादिते सर्वतः कर्पूराञ्चितदीपदीप्तिमिलिते रम्योपधानद्वये पार्वत्याः करपद्मलालितपदं मृत्युञ्जयं भावये। चतुश्चत्वारिंशद्विलसदुपचारैरभिमतैः मनः पद्मे भक्त्या बहिरपि च पूजां शुभकरां करोति प्रत्यूषे निशि दिवसमध्ये च स पुमान् प्रयाति श्रीमृत्युञ्जय पदमनेकाद्भुतपदम्। प्रातर्लिङ्गमुमापतेरहरः सन्दर्शनं स्वर्गदं मध्याह्ने हयमेधतुल्यफलदं सायन्तने मोक्षदं भानोरस्तमये प्रदोषसमये पञ्चाक्षराराधनं तत्कालत्रयतुल्यमिष्टफलदं सद्यो नवद्यं दृढं तत्कालत्रयतुल्यमिष्टफलदं सद्यो नवद्यं दृढम्। इति श्रीमदादिशङ्कराचार्य विरचिता श्रीमृत्युञ्जय मानसिक पूजा स्तोत्रम्।